कह दो संस्कृत भारती कार्यक्रम। नमो नमः महोदयः। नमो नमः महोदय। सर्वेभ्यः नमः। जनाः शनैः शनैः आगच्छन्ति। आं महोदय, इदानीं शेषा एव संख्या। वर्षाकालः अस्ति अत एव सर्वे आर्द्राः भविष्यन्ति। आगमने काठिन्यं स्यात्। जेपी सिंह का अस्ति भो? जगदम्बा प्रसाद सिंह महोदय। हरि ओम महोदय, नमो नमः। अद्य निद्रा भग्ना। प्रारम्भं कुर्मः महोदय। करोतु। आम्। सर्वेभ्यः नमः। अद्य अस्यां 10-रूप्यकक्षायाम् अस्याः प्रारम्भे अद्यतनं मङ्गलाचरणं कर्तुम् अहं श्रीमन्तं जगदम्बा प्रसाद सिंह महोदयं निवेदयामि। एषः महोदयः सम्प्रति रांची विश्वविद्यालय रांचीतः विद्यावारिधिं कुर्वन् अस्ति। पुनः महोदयः मूलतः उत्तरप्रदेशे गोण्डा जनपदात् अस्ति। अधुना अपि महोदयः ततः एव कक्षां कुर्वन् अस्ति। इदानीं महोदयम् अहं मङ्गलाचरणार्थं निवेदयामि। महोदयः। सर्वेभ्यो नमो नमः। उपस्थित गुरुजनान् प्रणम्य अहम् अद्यतन मङ्गलाचरणं वदिष्यामि। यं ब्रह्मा वरुणेन्द्ररुद्रमरुता स्तुन्वन्ति देवैस्तवै वेदैः साङ्गपदक्रमोपनिषदै गायन्ति यं सामगा ध्यानावस्थिते तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः। देवाय तस्मै नमः। धन्यवाद पप्पू महोदय। सर्वेभ्यो गुरुभ्यो नमो नमः। धन्यवादः महोदयः। इदानीं अद्य 10-रूप्यकक्षायाम् अद्यतनव्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं निवेदयामि। महोदयः। धन्यवादः। शोभनं सम्यक् रूपेण मङ्गलाचरणं जातमस्ति। अस्तु। सम्प्रति नाटकं किमस्ति अस्य विवेचनं जायमानमस्ति। तत्र केचन अंशाः अभवन्, अधुनापि केचन अवशिष्टाः सन्ति। तत्र 31 श्लोके यः विषयः आसीत् तस्य विवेचनं जायमानम् आसीत्। तत्र आसीत् अनुभाव विभावाभ्यां स्थायिना व्यभिचारिभिः विहित मुक्तैः कर्तव्यम् अंगिनः परिपोषणम्। एतस्य विवेचनं जातमासीत्। अतएव मया उक्तमासीत् यत् व्यभिचारी भावानां संख्या 33 अपि अधिका भवन्ति। अस्तु। तत्र अत्र अधस्तनपङ्क्त्याम् अर्थात् 32 श्लोकस्य प्रथमपङ्क्तौ शब्दः अस्ति विहितमुक्तैः। अहमपि
प्रथमवारं पठितवान् तर्हि मया चिन्तितं यत् गृहीतम् उक्तै अस्य अर्थः एव न स्पष्टः भवति स्म। गृहीतम् उक्तै नास्ति, गृहीत मुक्तै, गृहीतं च मुक्तं च गृहीत मुक्तं मुक्ते अतै गृहीत मुक्तै इति अत्र समासः अस्ति। तर्हि द्वन्द्व समासः पूर्वं कृत्वा तदनन्तरं तस्य तृतीया बहुवचने गृहीत मुक्तै, गृहीतं नहीं गृहीत गृहीतः मुक्तः च, तर्हि गृहीत मुक्तैः कर्तव्यम् अंगिनः परिपोषणम्। अर्थात विभावानुभाव व्यभिचारी भावेषु सर्वे अंशाः सर्वदैव भवेयुः इति आवश्यकमपि नास्ति, भवितुमपि नार्हति। अतएव आवश्यकता सत्यं ये विभावा ये अनुभावा ये व्यभिचारा भावा भवन्ति तेषां योजनं करणीयं, सर्वेषां सर्वत्रापि योजनं भवेत् इति आवश्यकता नास्ति। इत्थम् अंगिनः परिपोषणम् अनेन जायते। अंगिनः परिपोषणम् अर्थात् अंगी रसस्य, तर्हि अंगी रूपेण स्थायी भावः यः अस्ति तस्य पोषणम् अनेन प्रकारेण भवेदिति भवतु। एषः विषयः यः आगतः आसीत्। अग्रे अस्ति न चातिरसतो वस्तु दूरं विच्छिन्नतां नयेत् रसं वा न तिरोदध्यात् वस्त्वलंकार लक्षणैः। न चातिरसतो वस्तु दूरं विच्छिन्नतां नयेत्। अत्र अस्ति किं यत् वस्तुतः नाटकेषु त्रयः विषयाः भवन्ति। एतस्मिन् विषये वारं वारम् आगतमस्ति वस्तु नेता रसस्ते संवेदकः। तर्हि किं कस्यापि एकस्य वैशिष्ट्यं भवेत् किम्? एषः प्रश्नः अस्ति। अत्र धनञ्जयः कथयति यत् इत्थं न भवेत्। न च अतिरसतो वस्तु दूरं विच्छिन्नतां नयेत्। रसस्य तत्र समन्वयः, तत्र स्थितिः बहु दूर पर्यन्तं न गच्छेत्। अर्थात् केवलं रसदृष्ट्या एव नाटकं भवेत् इति न भवेत्। यतोहि वस्तु दूरं विच्छिन्नतां नयेत्। अन्यथा किं भविष्यति? वस्तु यत् तत्त्वमस्ति, वस्तु तत्त्वं यदस्ति तत्र विच्छिन्नता भविष्यति। यदि रसदृष्ट्या एव नाटकानि एतादृशी इत्थं सन्ति यत्र केवलं किमपि एकम् एव वस्तु विस्तरेण दत्तमस्ति, तर्हि तत्र नीरसता विराजते। मम मानसपटले एतादृशानि नाटकानि सन्ति यत्र किमस्ति यत् किमपि एकः अंशः विस्तरेण अस्ति, तर्हि नीरसता आगच्छति। अतएव रसः अपि भवेत्, परन्तु रसः एव केवलं बहु दूर पर्यन्तं तस्यैव प्रामुख्यं भवेत् इति न। अन्यथा वस्तुतत्त्वस्य विच्छिन्नता भविष्यति। परन्तु रसं वा न तिरोधातव्यं वस्तुअलंकार लक्षणैः। परन्तु इत्थमपि न भवेत् यत् वस्तु अलंकार लक्षणैः रसम् एव तिरोधातव्यं भवेत्। अर्थात् इत्थमपि न भवेत् यत् वस्तुनः विवेचने ये अलंकाराः लक्षणानि च सन्ति तेषाम् एव प्रयोगः विस्तरेण भवेत्, अपुनः रसतत्त्वमेव
दूरं गच्छेत् इत्थमपि न भवेत्। अर्थात तत्र समन्वयः स्यात्। वस्तुतः अत्र अन्ते अन्तिमे चरणे यदस्ति तत् अस्ति तिरोदध्यात् रसं वा न तिरोदध्यात्। रसः एव तिरोभूतः न भवेत् इति। परन्तु अग्रे यदस्ति स विषयः विवेच्य अस्ति। तत्र अस्ति वस्तु अलङ्कार लक्षणैः। वस्तु अलङ्कारः लक्षणं च। तर्हि वस्तुः च अलङ्कारः च लक्षणं च। तैः वस्तु अलङ्कार लक्षणैः। अत्रापि द्वन्द्वसमासः एव अस्ति। वस्तुतत्त्वम् अलङ्कारतत्त्वं लक्षणतत्त्वं च। अत्र वस्तुतत्त्वं तु सम्यक्, वस्तु अर्थात् कथावस्तु, परन्तु अलङ्कारतत्त्वं लक्षणतत्त्वं च इदं किञ्चित् भिन्नम् अस्ति। अत्र काव्यालङ्कारः इति अलङ्कारः नास्ति। भवतु नाम यदि काव्यालङ्कारः भवेत्, परन्तु लक्षणं किम्? अतएव लक्षणमपि भिन्नम्, अलङ्कारः अपि भिन्नः। वस्तुतः नाट्यालङ्काराः भिन्नाः सन्ति, नाट्यलक्षणानि अपि भिन्नानि सन्ति। नाट्यशास्त्रेषु उपमा रूपकादयः अलङ्काराः ये भवन्ति, ततः भिन्नाः अलङ्काराः बहवः सन्ति। ते अलङ्काराः नाट्यालङ्काराः इति कथ्यन्ते। पुनश्च तथैव नाट्यलक्षणानि भवन्ति। मया स्वकीये शोधकार्ये एतेषां विस्तरेण विवेचनं कृतमस्ति। तत्र नाट्यालङ्काराः के सन्ति, नाट्यलक्षणानि कानि सन्ति, पुनश्च मुद्रणाक्षसे कुत्र कुत्र नाट्यालङ्काराः आगताः सन्ति, कुत्र कुत्र नाट्यलक्षणानि सन्ति। तर्हि अत्र यत् वाक्यमस्ति तस्मिन् वाक्ये अलङ्कार शब्दः यः अस्ति सः नाट्यालङ्कार इति नाम्ना अस्ति। लक्षण इति शब्दः यः अस्ति सोऽपि नाट्यलक्षणानां निर्देशं करोति। तर्हि इत्थमस्ति यत् नाटकेषु केवलं रसतत्त्वस्यैव वैशिष्ट्यं न भवेत्, अन्यथा वस्तुतत्त्वं बाधितं भविष्यति। पुनश्च अग्रे उक्तमस्ति यत् इत्थमेव वस्तुतत्त्वस्य नाट्यालङ्काराणां नाट्यलक्षणानामपि इत्थं समावेशः न भवेत् येन रसतत्त्वमेव तिरोहितं भवेत्, तदपि न भवेत्। अर्थात् सर्वेषां समन्वयः भवेत् इति। अतएव नाटकेषु सर्वेषां तत्त्वानां सम्यक् रूपेण सन्निवेशः समावेशः भवेत् इति अत्र धनञ्जयेन निरूपितम् अस्ति। अस्तु, अग्रे विवेचितं यदस्ति तत् वस्तुतः बहु प्रसिद्धमस्ति। एतस्मिन् विषये प्रायः भवन्तः सर्वेपि जानन्ति। तथापि अत्र इदमागतमस्ति। सः विषयः अस्ति एको रसोऽङ्गी कर्तव्यो वीरः शृङ्गार एव वा अंगमन्ये रसाः सर्वे कुर्यान् निर्वहणेतुतम्। अत्र किमस्ति? एको रसोऽङ्गी कर्तव्यः शृङ्गारो वीर एव वा। रसानां द्वैविध्यं भवति।
नाटकेषु काव्येषु सर्वत्र कोऽपि एकः रसः यः भवति सः मुख्यः रसः परन्तु अन्ये रसाः अपि तत्र भवेयुः तर्हि यः रसः प्रधानतया अवस्थितो भवति मुख्यतया विराजते सः रसः तु अंगीरसः अस्ति अंगी वयम् अंगीरूपेण स्मः हस्तपादादि यत् अस्ति तत्सर्वम् अंगरूपेण भवति तर्हि अंगीरूपेण अर्थात सर्वत्रापि यस्य स्थितिः विराजते सः भवति अंगी इति अतएव कोऽपि एकः रसः अंगीरूपेण प्रधान रूपेण मुख्य रूपेण समग्रे नाटके विराजेत तत्र के रसाः एतादृशाः भवेयुः ये अंगीरूपेण भवेयुः अर्थात प्रधान रस रूपेण भवेयुः मुख्य रस रूपेण भवेयुः तत्र उक्तमस्ति यत् द्वयोः मध्ये कोऽपि एकः रसः मुख्यः भवेत् तर्हि कौ तौ तौ तत्र अस्ति श्रृंगारः भवेत् वीरः वा अर्थात श्रृंगार वीरयोः मध्ये कोऽपि एकः रसः एव प्रमुखः रसः नाटकेषु भवितुं समर्थः अस्ति इति परन्तु अनेके नाटककाराः अस्य उल्लङ्घनमपि कृतवन्तः सन्ति एकस्य नाम तु वयं स्पष्टतया जानीमः सः अस्ति भवभूति भवभूतिना किं कृतमस्ति सः कथयति यत् एको रसः करुण एव निमित्तभेदात् वारं वारं उत्तररामचरिते अस्य विवेचनम् अस्ति यत् उत्तररामचरित नाटके करुण रसः एव प्रधानः अस्ति अहं भवभूते कटु आलोचकोऽस्मि सः वारं वारम् इत्थं प्रतिपादयति यत् अस्मिन् नाटके करुणरसस्य प्राधान्यम् अस्ति स्थाने स्थाने रामस्य करुणो रसः इत्थम् अनेके श्लोकाः अनेकानि वाक्यानि प्राप्यन्ते यत्र प्रतीयते यत् अत्र अस्मिन् नाटके करुणस्य प्राधान्यमस्ति वयं काव्यप्रकाशादिषु दोषप्रकरणमपि पठितवन्तः स्म दोषप्रकरणे आगच्छति यत् पञ्चप्रकारकाः दोषाः भवन्ति पदे पदांशे वाक्येर्थे संभवन्ति रसेऽपि यत् पदे पदांशे वाक्ये अर्थे रसे च तत्रापि स्वयं मम्मटेनापि उक्तमस्ति यत् रसदोषः सर्वाधिकः महत्त्वपूर्णः अस्ति रसदोषः एव
अपकर्षकः अस्ति। काव्ये न्यूनताम् आनयति रसदोषः। रसदोषेषु एकः दोषः भवति स्वशब्दवाच्यता दोषः। अर्थात यदि किमपि नाटकं प्रचलति, यदि कोऽपि भवता सह उपविष्टः अस्ति, सः यदि कथयति यत् पश्यतु केन प्रकारेण अत्र करुणरसः अस्ति, भवान् करुणरसस्य नाटके इत्थं मग्नः अस्ति यत् तत्र भवान् भावावेशयुक्तः अस्ति। तस्मिन्नेव समये कोऽपि कथयति यत् पश्यतु अत्र करुणरसः अस्ति, रसभङ्गः जातः। अतएव स्थाने स्थाने भवभूति इत्थं कथयति यत् अत्र करुणरसः करुणरसः करुणरसः। अतएव तत् सम्यक् नास्ति। वस्तुतः तेन 32 स्थानेषु करुण शब्दस्य शोक शब्दस्य वा उल्लेखः उत्तररामचरिते कृतः अस्ति। एकः यः शोधकार्यं कृतवान् अस्ति स एव गणनां कृत्वा उक्तवान् अस्ति। तर्हि अनेन प्रकारेण स्वशब्दवाच्यता दोषः आगच्छति। तस्मिन् समये भग्नः जायते। अरे करुणरस कारणात् अश्रुधारा यदि प्रवहति, तस्मिन् समये कोऽपि कथयति यत् करुणरसः अस्ति, भङ्गः जायते। भवतु नाम इदं तु भिन्नं तत्त्वमस्ति। परन्तु अपरत्र यदि वयं पश्यामः तदा किं पश्यामः? उत्तररामचरिते भवभूतिना करुणरसः एव प्रधानः रसः, अङ्गिरसः इति प्रतिपादितः अस्ति। मया मुखात् अकस्मात् उत्तररामचरिते इत्यस्य स्थाने उत्तरे रामचरिते मम मुखात् आगतम् आसीत्। वस्तुतः एकः प्रश्नः प्रायः आगच्छति, उत्तरे रामचरिते भवभूतिर्विशिष्यते। अर्थात उत्तरे रामचरिते अर्थात इत्यस्य कः अर्थः? उत्तर रामचरिते तत्र नास्ति, उत्तरे रामचरिते अर्थात रामचरित्रस्य यः उत्तरभागः अस्ति, उत्तरकाण्डम् अस्ति, रामानन्दसागरेण रामायणस्य दूरदर्शन दृष्ट्या स्थापनं कृतम्। परन्तु तेन उत्तरकाण्डस्य स्थापनं न कृतम् आसीत्। यतोहि उत्तरकाण्डे बहवः एतादृशाः विषयाः भवन्ति येषां विषये प्रश्नः आगच्छति, उङ्गुलीनिर्देशः भवति, रामस्य चरित्रविषये प्रश्नाः जायन्ते। अतएव सः उत्तरकाण्डस्य प्रदर्शनं न कृतवान्। परन्तु जनानाम् आग्रहेण किञ्चित् कालानन्तरं सः उत्तरकाण्डमपि प्रदर्शितवान्। तर्हि उत्तरकाण्डस्य या कथा अस्ति, याः कथाः सन्ति, तासां प्रदर्शने काठिन्यं भवति। अतएव
उच्यते यत् एषः यः भावभूतिः अस्ति सः उत्तररामचरिते किञ्चित् वैशिष्ट्यं प्रदर्शितवान् अस्ति। तत्र अनेके विषयाः सन्ति। अतएव उत्तरे रामचरिते भावभूतिः विशेष्यते, अर्थात् उत्तर रामचरितस्य उत्तरभागस्य विवेचने सः बहु महत्वपूर्णः अस्ति। यथा एकं लघु उदाहरणं ददामि। तत्र शम्भूकस्य वधः अस्ति, बहु महत्वपूर्णः विषयः। रामायणे उल्लेखः अस्ति यत् शम्भूको नाम एकः शूद्र ऋषिः आसीत्। सः तपस्यां करोति स्म, अत एव कस्यापि ब्राह्मणपुत्रस्य मृत्युः अभवत्। रामः किं कृतवान्? शम्भूकस्य वधं कृतवान्। अत्र दोषः अस्ति, रामोपरि आक्षेपः आगतः, परन्तु उत्तररामचरिते तेन किं कृतमस्ति? शम्भूक विषये तत्र वाक्यम् आगच्छति यत् कोऽपि शूद्रमुनिः अधः लम्बायमानो भूत्वा अधोमुखो भूत्वा अग्निप्रज्वलनं कृत्वा वने धूमं पिबति स्म। धूमपः इति शब्दः अस्ति। अतएव सः तु सम्यक् न करोति स्म। वनेषु यदि वयम् अग्निं ज्वालयामः तदा आधुनिककाले वदिष्यामः यत् पर्यावरणस्य समस्या आगमिष्यति। इत्थं भावभूतिना तत्र धूम इति शब्दस्य प्रयोगं कृत्वा पुनश्च सः सम्यक् रूपेण तपस्यां न करोति स्म। सः अधोमुख भूत्वा उपरि वृक्षोपरि स्थितो भूत्वा लम्बायमानः धूमरूपेण तपः करोति स्म। तर्हि इत्थं सः सम्यक् न करोति स्म, अतएव सः तत्र दोषभाक् अस्ति। अनेनैव प्रकारेण स्थाने स्थाने तेन अनेके विषयाः इत्थं स्थापिताः सन्ति। यथा सम्प्रत्येव एषः विषयः आगतः आसीत् सीतायाः परित्यागस्य। सीतापरित्यागः अंशतः तु नास्ति, परन्तु सीतापरित्यागस्य स्थितिः आगता तस्मिन्नेव समये सीता कथयति दुःखेन युक्ता आसीत् सा, गर्भपात युक्ता आसीत् सा। तस्याः मनसि अभवत् यत् अहं वनं प्रति गमिष्यामि। तदा एषः विषयः आगतः। अतएव सः रामः किं कृतवान्? वने प्रेषितवान् सीतां। तर्हि सः तु दोषमुक्तः जातः। इत्थमेव भवभूतिना एते विषयाः स्थापिताः सन्ति। अत्रैव एकम् अन्यं विषयं कथयामि, यः विषयः अनेन सम्बद्धः नास्ति। एकः विषयः आगच्छति यत् द्रोणाचार्यः कस्य अंगुष्ठम् एकलव्यस्य अंगुष्ठं स्वीकृतवान् आसीत्। एकलव्यः यः आसीत् सः द्रोणाचार्यम् एव गुरुः
गुरुं स्वीकृत्य एकाकी रूपेण धनु सञ्चालनं करोति स्म। द्रोणाचार्यः गतवान् तत्र, सः बहु प्रसन्नः अभवत्। परन्तु तेन किं कृतम्? एषा एव कथा प्राप्यते यत् सः गुरु ऋणरूपेण तस्य अंगुष्ठं स्वीकृतवान् आसीत्। एषा एव घटना आगच्छति। वस्तुतः अस्ति किम्? अधुना आर्चरी इति कथ्यते। अत्र दीपिका या आर्चरी इत्यस्याः बहु प्रसिद्धा अस्ति, यस्याः विवाहः सम्प्रति एव राज्यामेव अभवत्। सा विश्वे स्थानं स्वीकरोति। न जानामि भवन्तः सर्वे दृष्टवन्तः सन्ति न वा? आर्चरी यत् भवति, तीरन्दाजी इति यत् कथ्यते, तत्र अंगुष्ठस्य आवश्यकता न भवति। इत्थं यदि भवन्तः पश्यन्ति, इत्थं धनुः चालनं भवति। तत्र अंगुष्ठस्य आवश्यकता नास्ति। परन्तु वयं पश्यामः, अस्माभिः अपि क्रीडन समये इत्थं कृतमस्ति। तीरसन्धानम् इत्थं कुर्मः, तत् उचितं न भवति। अनेन प्रकारेण तीरसन्धानं क्रियते। सः सम्यक् रूपेण न करोति स्म, अंगुष्ठं स्थापयति स्म। अतः एव द्रोणाचार्य उक्तवान् यत् भवान् स्वकीयम् अंगुष्ठं ददातु, यतोहि अंगुष्ठस्य आवश्यकता एव नास्ति। इत्थं द्रोणाचार्यः दोषमुक्तः जायते। ऐसा अन्या कथा अस्ति। अस्तु, तर्हि भवभूतिना किं कृतं? यत् करुणरसस्यैव प्राधान्यं स्थापितम्। पुनश्च उत्तररामचरिते तत्र करुणरसः एव अंगिरसः अस्ति। इत्थमेव अनेके नाटककाराः एतादृशाः अभवन्, ये भिन्न भिन्न दृष्ट्या रसानां अंगित्वं स्थापितवन्तः सन्ति। तत्र मम एकम् अपरमपि कार्यमस्ति, यत्र दार्शनिक नाटकानाम् अहं विवेचनं कृतवान् अस्मि। तेषु नाटकेषु प्रायः सर्वाण्यपि नाटकानि शान्तरसप्रधानानि नाटकानि सन्ति। तर्हि तत्र नाटककाराः नाट्यशास्त्रीयं सिद्धान्तं न स्वीकुर्वन्ति, तेषां पालनं न कुर्वन्ति। तर्हि अत्र यदुक्तमस्ति, एको रसोऽङ्गी कर्तव्यः शृङ्गारो वीर एव वा, इदं तु सम्यक्। परन्तु नाटककाराः तत्र परिवर्तनम् अपि कृतवन्तः सन्ति। वस्तुतः एषः विषयः यः अस्ति, सः साक्षात् भरतमुनिना उक्तः नास्ति। सः इत्थं न कथयति यत् कः रसः अंगिरसरूपेण भवेत् इति, परन्तु एषः अपि कथयति, अग्रे गत्वा विश्वनाथादयः अपि स्वीकुर्वन्ति यत् कोऽपि एकः एव रसः भवेत् अंगिरूपेण, सः शृङ्गारः भवेत्, वीरो वा भवेत्। अस्तु, एषः सिद्धान्तः सम्यक् एव अस्ति, यत् मुख्य काव्येषु नाटकं रम्यं, तर्हि रमणीयतायाः प्रदर्शनार्थं
श्रृंगार रसः भवेत् वीरः या अथवा रसः भवेत् स एव वस्तुतः उत्कृष्टः अस्ति। अतएव श्रृंगारो वीर एव इति यत् धनञ्जयेन उक्तम् अस्ति अथवा अन्यैः नाट्यशास्त्रकारैः अपि उक्तम् अस्ति तत् सम्यक् एव अस्ति। अहं तस्य खण्डनं न करोमि, परन्तु ये नाटककारः अभवन् ते स्वकौशलेन किञ्चित् भिन्नतया अपि प्रदर्शितवन्तः सन्ति। अतएव कथ्यते यत् जहाँ न जाए रवि वहां जाए कवि, अर्थात कवयः तु शृङ्खला भवन्ति, ते किञ्चिदपि लिखिष्यन्ति केनापि प्रकारेण, तत्र मैथमेटिक्स् नास्ति। अतएव ते किमपि प्रतिपादयन्ति, तेषां प्रतिपादनं तर्हि इत्थम् एषः विषयः यः अस्ति सः अपि स्वीकार्यः अस्ति यत् केचन एतादृशाः सन्ति ये भिन्नतया नाटकेषु अन्यरसानामपि अङ्गित्वं स्थापितवन्तः सन्ति, परन्तु मुख्यतया एषः एव भवेत्, श्रृङ्गारः भवेत्। पुनः अग्रे उक्तमस्ति अंगमन्ये रसाः सर्वे कुर्यान्निर्वहणे कृतम्। अन्ये ये रसाः सन्ति ते अंगरूपेण भवेत्, अर्थात अन्ये ये रसाः अवशिष्टाः सन्ति, अर्थात श्रृंगार रसः यदि अंगीरूपेण अस्ति तदा सप्त अष्टवा रसाः अंगरूपेण भविष्यन्ति, अर्थात ते परिपोषणं करिष्यन्ति मुख्यस्य रसस्य। तर्हि रसस्य कृते एते अंगरूपेण भविष्यन्ति, अतएव अन्येऽपि रसाः अंगरूपेण भवेयुः इति। अस्तु, अंतिम चरणे उक्तमस्ति कार्यं निर्वहणेत् भूतम्। कार्यं निर्वहणे अद्भुतम्। निर्वहणे अर्थात निर्वहन संधौ मुखम प्रतिमुखम गर्भ विमर्शो निर्वहणं च अथवा उपसंहृति। निर्वहणं कथयतु अथवा उपसंहृति कथयतु, एकः एव विषयः अस्ति, पर्यायरूपेण अस्ति। तर्हि निर्वहणे अर्थात उपसंहृतौ निर्वहन संधौ निश्चयेन अद्भुत रसस्य सन्निवेशः भवेत्। वस्तुतः नाटकस्यान्ते अथवा वयं चलचित्रादिकं पश्यामः, प्रायः किं भवति, अन्ते किञ्चित् अद्भुतं आगच्छति, तर्हि तत्र अद्भुत रसस्य सन्निवेशः स्यात् निर्वहन संधौ इति तु आवश्यकम्। निश्चयेन सर्वत्रापि इत्थमेव भवति यत् नाटकस्यान्ते अद्भुत रसस्य वयं प्राप्तिं कुर्मः। अहं पुनः कथयामि यत् चलचित्रादिषु अपि वयं सर्वत्रापि इत्थमेव पश्यामः यत् अन्ते गत्वा किञ्चित् विशिष्टम् अद्भुतं भवति, पुनः सर्वं नायकदृष्ट्या आगच्छति। तर्हि इत्थम् अद्भुत रसस्य अंगरूपेण स्थापनम् अन्ते
निश्चयेन भवेदिति। तर्हि एकोनसोऽङ्गी कर्तव्य सिंगार ये वीर सिंगार एव अंगमन्ये रसा सर्वे कुर्यात् निर्वहणे अद्भुतम्। अद्भुतम् कुर्यात् निर्वहणे, निर्वहणे अद्भुतम् कुर्यात्, अद्भुत रसस्य स्थापना भवेत्। अस्तु अग्रे। दूराध्वानं वधं युद्धं राज्य देशादि विप्लव संरोधम भोजनं स्नानं सुरतं चानुलेपनम अंबर ग्रहणादीनि प्रत्यक्षाणि न निर्दिशेत्। नाटकेषु एते विषयाः न प्रदर्शन्ते। ते विषयाः के सन्ति? दूराध्वानं, बहु दूरतः यदि ध्वनि भवेत् सा ध्वनि एव न श्रूयेत। परन्तु नाटकेषु इत्थं भविष्यति, अधुना चलचित्रेषु इत्थं न भविष्यति। चलचित्रे तु किञ्चित् वैशिष्ट्यं जायमानमस्ति, अतएव नाटकेषु इदं न भवेत्। दूराध्वानं, दूरतः ध्वनि, तर्हि रंगशालायां ये सर्वे उपविष्टाः भविष्यन्ति तेन श्रोष्यन्ति। अतएव दूराध्वानं न भवेत्, वधं न भवेत्, कस्यापि वधः तत्र न प्रदर्शनीयः। वस्तुतः एतस्मिन् विषये विवादः अस्ति। केचन कथयन्ति यत् मृत्युः प्रदर्शनीयः भवेत्, परन्तु वधः इदं सम्यक् न भवति। यतोहि सामाजिकेषु लघु लघु बालकाः अपि भवितुमर्हन्ति, तेषां कृते वधस्य यदि प्रदर्शनं वयं करिष्यामः तत् उचितं न भविष्यति। अतः एव वधं न भवेत्, युद्धमपि न भवेत्। युद्धस्य सूचना भवेत्, परन्तु युद्धं साक्षात् सामान्यरूपेण किञ्चित् प्रदर्शनीयं भवेत्, परन्तु पूर्णतया युद्धं न प्रदर्शितं भवेत्। पुनः राज्य देशादि विप्लवं, राज्य विप्लवं देशादि विप्लवं न भवेत्। तर्हि इत्थं राज्य विप्लवमपि न भवेत्, देश विप्लवमपि न भवेत्। पुनः संरोधः न भवेत्। संरोधः अर्थात् मण्डलीकृत्य कस्यापि किमपि अहितकरं किमपि न भवेत्, इत्थं संरोधः इति। तर्हि संरोधमपि न भवेत्, भोजनं न भवेत्, स्नानं न भवेत्, सुरतमपि न भवेत्, संभोगादिकम् अपि न प्रदर्शनीयम्, अनुलेपनमपि, अनुलेपनं कस्यापि, अधुना तु चलचित्रादिषु ये भवन्ति तेषां मर्दनादिकं प्रदर्श्यते, इत्थं नाटकेषु न प्रदर्शनीयम् इति। पुनश्च अंबरग्रहणादीनि, वस्त्रग्रहणं, द्रौपद्याः यथा चीरहरणं जातमासीत् तथा एतादृशाः विषयाः अपि न प्रदर्शनीयाः। तर्हि अंबरग्रहणादीनि प्रत्यक्षाणि न निर्दिशेत्। प्रत्यक्षतया एतेषां निर्देशः न भवेत्, प्रत्यक्षतया एतेषां प्रदर्शनं न भवेत्। यद्यपि एते विषयाः सन्ति, परन्तु तेषां विषयाणां सूचना दातव्या। एतदर्थमेव सूच्यकथांशानां विवेचनं भवति, विस्कम्भकादीनां विवेचनं भवति। तर्हि तत्र अर्थोपक्षेपकद्वारा एतेषां विषयाणां स्थापनं भवेत्, परन्तु साक्षात् रङ्गमञ्चोपरि एते विषयाः नैव प्रदर्शनीयाः भवेयुः इति। तर्हि पुनः एकवारं दूराध्वानं, वधं, युद्धं, राज्यदेशादि विप्लवं, संरोधं, भोजनं, स्नानं, सुरतं, अनुलेपनं,
अंबरग्रहणम वस्त्रग्रहणम यथा द्रौपद्याचीराधनम प्रत्यक्षाणि न निर्देशे प्रत्यक्षतया तेषां निर्देशः न भवेत् इति। अस्तु, अग्रे अस्ति नाधिकारी वदं क्वापि त्याज्यमावश्यकं न च। अधुना अस्ति किं नाधिकारी वदं क्वापि त्याज्यम् आवश्यकं न च। अधिकारी वदं न भवेत्। अरे अधिकारी तु फलस्य प्राप्तिं करोति। कः अधिकारी भवति नाटकेषु? यः फलस्य भोक्ता भवति। तर्हि यः फलस्य भोक्ता भवति तस्य वधः कथं भविष्यति? तस्य वधः तु भविष्यति एव नहीं। अस्य आवश्यकता एव नास्ति। परन्तु धनञ्जयः कथयति अधिकारी वधं न भवेत्। अरे अधिकारी वधः यदि भविष्यति तदा तु नाटकम् एव न भविष्यति। यतोहि अधिकारी कः भवति? फलस्वामी तु अधिकारी भवति। फलं यः प्राप्नोति तर्हि फलस्य प्राप्ति अर्थात राक्षसः यः अस्ति तस्य वधः एव भवेत् तर्हि मुद्राराक्षसनाटकं कथं भविष्यति? अतएव अधिकारी वधस्य उल्लेखः यत् अनेन धनञ्जयेन कृतमस्ति तत् सम्यक् न प्रतिभाति, परन्तु भवति नाधिकारी वधम्। अधिकारी अर्थात फलभोक्ता यः अस्ति तस्य वधः न भवेत्, न प्रदर्शनीयः। पुनः क्वापि त्याज्यम् आवश्यकं न च। आवश्यकं किञ्चित् वस्तु यदस्ति तत् त्याज्यमपि न भवेत्। इत्थं किमपि वस्तु यत् आवश्यकम् अस्ति, यस्य प्रदर्शनम् आवश्यकम् अस्ति तद् वस्तु अपि इत्थं न भवेत् यत् प्रदर्शितं न भवेत्। अर्थात् तेषां प्रदर्शनम् अपि निश्चयेन भवेत् इति। अस्तु, अग्रे एकाः चरितैकार्थं नित्यमासन्ननायकं पात्रैस्त्रिचतुरङ्गं तेषाम् अन्त्यस्य निर्गमः। बहूनाम् अङ्कानां समावेशः भवति नाटकेषु। तर्हि एकस्मिन् अङ्के किं प्रदर्शनीयं भवेत्? एषः प्रश्नः आगच्छति। तर्हि धनञ्जयः कथयति एकाः चरितैकार्थम् इत्यम् आसन्ननायकम्। अत्र उक्तमस्ति यत् एकस्मिन् अङ्के कस्यापि एकस्य दिनस्य घटनायाः एव उल्लेखः स्यात्। अर्थात् बहूनां दिनानां घटनानां निर्देशः अथवा सन्निवेशः एकस्मिन् अङ्के न भवेत्। अर्थात् किञ्चित् कालव्यापी यः विषयः भवति तस्यैव प्रदर्शनं तत्र भवेत्। पुनः आसन्ननायकं, नायकस्य आसन्नता तत्र भवेत्। अर्थात् नायकस्य ये आसन्न रूपेण भवन्ति, नायकस्य निकटस्थाः ये भवन्ति तेषाम् अपि अत्र प्रवेशः भवेत्, तेषाम् अपि तत्र प्रदर्शनं तत्र भवेत् इत्यपि भवितुमर्हति। पात्रैस्त्रिचतुरैरङ्कं तेषाम् अन्त्यस्य निर्गमः। अत्र केचन विषयाः सन्ति ये विवेच्याः सन्ति। यदा कोऽपि एतादृशः अंशः आगच्छति तदा मम मनसि यः विचारः आगच्छति तेषाम् उल्लेखं कर्तुम् अहं प्रयतामि। अत्र वस्तुतः अस्ति किं यत्
तत्र कस्यापि एकस्यैव दिनस्य घटनानां सूचना उल्लेखः एकस्मिन् अंके भवेत्। एषः विषयः सम्यक् अस्ति। वस्तुतः अस्माकं नाट्यशास्त्रे अस्य विवेचनं बहु विस्तरेण नास्ति, परन्तु पाश्चात्य नाटकेषु अर्थात पाश्चात्य नाट्यशास्त्रे अस्य प्रतिपादनम् अस्ति यत् नाटकेषु केन प्रकारेण व्यवस्थापनं। एतदर्थं तत्र अन्वितित्रयस्य उल्लेखः अस्ति। यूनिटी ऑफ टाइम, यूनिटी ऑफ एक्शन and unity of place. कार्यान्विति, कालान्विति, स्थानान्विति च। कार्यान्विति, कालान्विति, स्थानान्विति च। तत्र उक्तमस्ति यत् पाश्चात्य नाटकेषु पूर्वम् इत्थम् आसीत् यत् यदि वयं नाटकस्य प्रदर्शनं कुर्मः तदा इत्थं न भवेत् यत् अधुना रांची क्षेत्रस्य वर्णनं जायमानम् अस्ति, द्वितीय क्षणे मुम्बई क्षेत्रस्य वर्णनं भवेत्। तत्र स्थानान्वितिः भवेत्, अर्थात एकस्यैव स्थानस्य विवेचनं भवेत्। तथैव कालान्विति, कालान्विति अर्थात एकस्यैव कालस्य विवेचनं भवेत्। एषः विषयः अत्र अस्ति। एक दिनस्यैव घटनायाः विवेचनं भवेत्। पुनश्च कार्यान्विति, यूनिटी ऑफ एक्शन, अर्थात कार्यम् इत्थं प्रदर्शितं भवेत् येन तत्र भङ्गः अपि न दृष्टः भवेत्। इत्थम् अन्वितित्रयस्य स्थापनं नाटकेषु भवेत् इति पाश्चात्याः स्वीकुर्वन्ति। यूनिटी ऑफ एक्शन, यूनिटी ऑफ प्लेस and unity of time. इत्थं बहूनि चलचित्राणि अपि निर्मितानि सन्ति अस्माकं। बहु पूर्वं यस्य अहं बहु प्रशंसकः अस्मि, बहु पूर्वं तत् चलचित्रम् आगतम् आसीत्, जागते रहो। राज कपूरस्य अस्ति। तत्र अस्ति किम्, अधुना तु सर्वत्रापि अनेके भवन्तः सर्वे सन्ति हजारीबागतः। हजारीबागे अपार्टमेंट संस्कृतिः यदा आगता तस्मिन्नेव समये ताराकान्त शुक्लः तत्र एकं फ्लैट स्वीकृतवान् आसीत्। प्रथम अपार्टमेंट अस्ति। तथैव मुम्बई नगर्यां यदा अपार्टमेंट संस्कृतिः आगता आसीत् तद्द्वारा एव तेन जागते रहो इति चलचित्रं निर्मितम् आसीत्। तत्र प्रायः घण्टात्रयस्य वर्णनमस्ति। प्रायः घण्टात्रयमध्ये एव सर्वं समाप्तं जायते, कथा सर्वं समाप्ता जायते। तर्हि तत्र तेन किं कृतं? कालान्वितिः, कार्यान्वितिः, स्थानान्वितिः, त्रयाणाम् अन्वितीनां समाहारः तेन कृतः। इत्थमेव 36 घंटे, अच्छा, अनोखी रात इत्यादि चलचित्राणि
अभवन् अस्माकं देशे तत्र इत्थमेव कृतमस्ति। परन्तु तथा तु भवितुं नार्हति। परन्तु अत्र उक्तमस्ति यत् अंकेषु यस्याः घटनायाः वर्णनं भवेत् सा घटना केवलम् एकस्यैव दिनस्य घटनायाः उल्लेखः तत्र भवेत् इति। पुनश्च तत्र अस्ति यत् नायकः अपि तत्र उपस्थितो भवेत्, अथवा यदि साक्षात् नायकः तस्मिन् अंके न विराजते तथापि तस्य निकटस्थाः केचन भवेयुः एतादृशाः येन नाटके तस्य विद्यमानता प्रतीयेत। परन्तु अस्यापि खण्डनं कृतवन्तः सन्ति नाटककाराः। नाटककारः भास यस्य नाटकं प्राप्तानि सन्ति अस्माभिः, प्राप्तेषु नाटककारेषु सः प्रथमः अस्ति। तस्य प्रतिज्ञा यौवनरायणं नाटकमस्ति। तत्र उदयनः नायकः अस्ति, परन्तु उदयनः पात्ररूपेण कस्मिन्नपि अंके नागतः, पात्रमेव नास्ति, सः नायकः। परन्तु सः पात्ररूपेण सः नास्ति। चलचित्राणि अपि इत्थं निर्मितानि सन्ति, मम स्मरणे ध्याने इत्थमपि अस्ति। तर्हि नाटककाराः इत्थम् अपि भवन्ति ये किञ्चित् वैशिष्ट्यं स्थापयन्ति। परन्तु अत्र उक्तमस्ति यत् नायकस्य चरित्रं साक्षात् तत्र विवेचितं स्यात्, स्वयं नायकः भवेत् अथवा तस्य कोऽपि आसन्नः कोऽपि भवेत्, इत्थं नायकः भवेत्। तदनन्तरं भवति एतावदेव। अपरस्मिन् दिवसे अग्रिमम् अंशं करिष्यामि। अत्र यदि कोऽपि प्रश्नः स्यात् कस्यापि मनसि। जी नमो नमः आचार्य। नमः। किञ्चित् आगतमस्ति भिन्नम् अंशः। मुद्रा राक्षसम् इति यस्य नाटकस्य यदि नामाङ्कनं जातं किञ्चित् भवतां मुखात् श्रोतुम् इच्छामि। मुद्रा राक्षसम्। अधुना समयः अधिकः नास्ति। अतो एव श्वः कथयिष्यामि। श्वः समीचीनम्। अन्यः कोऽपि प्रश्नः या बहु शीघ्रतया तस्य उत्तरं दातुं शक्यते। श्वः एकवारं भवान् स्मारयिष्यति यदि मम स्मरणे न भवेत् तर्हि। आम् आम्। अन्यः कोऽपि प्रश्नः भवतु। महोदयः नमो नमः, पप्पु अस्मि अहम्। अत्र व्याकरणदृष्ट्या एकः प्रश्नः अस्ति। यथा भवद्भिरुक्तं गृहीतमुक्तः इति, गृहीतश्च मुक्तश्च तैः गृहीतमुक्तैः। तत्र इत्थं भविष्यति गृहीतश्च मुक्तश्च गृहीतमुक्ते मुक्तं भवति, तर्हि गृहीतमुक्ते अतैः गृहीतमुक्तैः। तर्हि महोदयः अत्र शब्दद्वयमेव अस्ति, तर्हि द्विवचनस्य प्रयोगः कथं न? इत्थं चिन्तितम् आसीत् यत् अत्र तु द्विवचनस्य प्रयोगः एव भवेत्, परन्तु बहवः विषयाः गृहीताः बहवः विषयाः मुक्ताः, अनेन प्रकारेण
तत्र इत्थं वक्तुं शक्यते इति। परन्तु गृहीत मुक्त इति शब्दः एव अस्ति, गृहीतम् उक्त इति शब्दः नास्ति। न गृहीत मुक्ताभ्यामपि भवितुम् अर्हति। नहीं, मम मनसि अपि इदम् आगतमासीत् यत् अत्र तु द्विवचनं भवेत्। तर्हि तत्र मया चिन्तितं यत् गृहीताः बहवः विषयाः भविष्यन्ति, मुक्ताः च बहवः विषयाः भविष्यन्ति, तेषां सर्वेषां कृत्वा गृहीतमुक्तैः इति भवेत्। यतोहि अत्र प्रयोगः एतादृशः अस्ति। अस्तु महोदय। किं कुर्मः, अत्र अस्ति इत्थमेव। आं महोदय। भवतु तर्हि शान्तिपाठः भवेत्। आं महोदय। श्रीमन्तः जगदम्बाजी जगदम्बप्रसाद महोदयाः ध्वनि सम्यक्तया न आयाति। शांति मंत्र मध्ये मंत्र शांति मंत्रः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। नमो नमः सर्वेभ्यो। आचार्यवर्यं नमो नमः। प्रणमामि आचार्य। नमो नमः महोदय। सर्वेभ्यः नमः।